वागर्थावे संपृक्तो वागर्थ प्रतिपत्ते जगतः पितरो वंदे पार्वती परमेश्वरो। अहम डॉक्टर राजकुमारः संस्कृतशौर्यं सचिवः अद्य कार्यक्रमस्य संयोजकः। अद्य संस्कृतशौर्यम् अनुसन्धानसंस्थान वाराणसीतः नेशनल ई-कॉन्फ्रेन्स् अद्य 14 दिनाङ्कः। अद्य व्याख्यानस्य विषयः किमस्ति? राष्ट्रीय शिक्षा नीति 2020 संदर्भ में भारतीय ज्ञान परंपरा इति अद्य विषयः अस्ति। अद्य कार्यक्रमस्य विशिष्ट वक्ता अस्ति अद्य कार्यक्रमस्य विशिष्ट वक्ता अस्ति डॉक्टर ए चारुकेश महोदय। भवान सहायक आचार्य शिक्षा शास्त्र विभाग केंद्रीय संस्कृत विश्वविद्यालय तिरुपति तः। महोदय संस्कृत शौर्यं अनुसंधान संस्थान तः यदि संयोजकः अस्ति तर्हि संयोजकस्य कृते अहं भवान् हार्दिक स्वागतम् अभिनन्दनं करोमि। अद्य कार्यक्रमस्य संयोजकः अस्ति प्रोफेसर नीलाभ तिवारी गुरुवरस्य पक्षतः अहं हार्दिक स्वागतम् अभिनन्दनं करोमि। संस्कृतशौर्यम् अनुसन्धान संस्थान यदा सदस्यगणतः अहं हार्दिक स्वागतम् अभिनन्दनं करोमि। अद्य वक्ता अस्ति संस्कृतशौर्यम् अनुसन्धान संस्थान यदा श्रोता अस्ति श्रोता तं हार्दिक स्वागतम् अभिनन्दनं करोमि। अद्य कार्यक्रमस्य व्याख्यानस्य विषयः अस्ति यदा वक्ता मुखेन्तः यदि व्याख्यानं यदा विषयः अस्ति भारतीय ज्ञान परंपरा तथा राष्ट्रीय शिक्षा नीति 2020 शिक्षा का उद्देश्य इति। सर्वे जानन्ति महोदय तिरुपतितः नूतन शिक्षा क्षेत्रे कार्यं करोति। इदानीं सर्वे शोधछात्राः अपि जानाति। व्याकरण विभागतः मम मित्रः राजेश मण्डल अस्ति सर्वे तस्य अहं पूर्वं वार्तां कृतवान् कि महोदयतः शोधपत्रं बहु शिक्षाक्षेत्रे नूतन प्रयोगस्य कृते शोधपत्रं 20 शोधपत्रं प्रकाशितवान्। पुस्तकमाध्यमेन नूतन कार्यं पुस्तकमाध्यमेन अपि अद्य वक्तां कृतवान्। इदानीं गुरुवरः अपि प्रशंसा कृतवान् अद्य वक्तास्त। अतः महोदयः आगच्छतु संस्कृतशौर्यं महोदय हार्दिक स्वागतम् अभिनन्दनं करोमि। मुखेन्तः अद्य वक्ता मुखेन्तः आगच्छतु व्याख्यानं शृणोतु। धन्यवादः महोदय। सर्वेभ्यः नमस्काराः। यो अन्तः प्रविश्य मां वाचाम् इमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरः स्वधाम्ना अन्याश्च हस्तचरणश्रवणात् त्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। पदाङ्गसन्धिपर्वाणं स्वरव्यञ्जनभूषितं यमाहुरक्षरं दिव्यं तस्मै वागात्मने नमः। संस्कृतशौर्यम् अनुसंधान संस्थानं रामनगर वाराणसी उत्तर प्रदेश संस्थया आयोज्यमान अस्मिन् कार्यक्रमे मम आहूतवन्तः इति महत् सौभाग्यस्य विषयः। मह्यं दत्ता विषयः भवति राष्ट्रीय शिक्षा नीति 2020 इति संदर्भे भारतीय ज्ञान परंपरा तत्र च विशिष्य शिक्षायाः उद्देश्यानि इति स्वीकृतविषयः मया। अस्मिन् संदर्भे अस्मिन् यत्किमपि मया अवलोकितम् आलोचितं राष्ट्रीय शिक्षानीतौ एवं च भारतीय ज्ञान परंपरायां तत्सर्वं प्रायशः वक्तुम् अथवा प्रतिपादने कदाचित् कष्टं भवेत्। तथापि अयं जनः तु कुतो वा नूतनं वस्तुं वयम् उत्प्रेक्षितुं क्षमः वचो विन्यासं वैचित्र्यमात्रमत्र विचार्यताम् इति कथनात् पुरस्सरम् अयं जनोपि कश्चन प्रयासः कृतः वर्तते। कृतस्य प्रयासस्य श्रमस्य च सारभूतत्वम् अत्र प्रतिपादयितुम् अहम् ईहे।
एवं च पुनरेकवारं हार्दान् धन्यवादान् समर्पयामि यत् डॉक्टर राजकुमार महोदयः, नीरज तिवारी महोदयाः एतेषां स्नेह कारणेन अयं जनः अत्र भवत्सु उपस्थितः वर्तते इति। तर्हि अधिकं समयं अस्मिन्नेव न आयापयित्वा अहं विषयं प्रवेष्टुम् इच्छामि। यथा अहम् उक्तवान्, राष्ट्रिय शिक्षा नीति 2020 एवं च तस्य च संदर्भे भारतीय ज्ञानपरम्परायाः संदर्भे च शिक्षायाः उद्देश्यानि इति। वस्तुतः का नाम शिक्षा इति अस्माकं संशयः भवति। वयं शिक्षाशास्त्रविभागे कार्यं कुर्मः। अस्माकम् आदिनम् एकः प्रश्नस्तु उद्भवति। यद्भवति अस्माकं सः प्रश्नः का नाम शिक्षा इति। यतोहि शिक्षाशास्त्रम् अस्माकं वर्तते इत्यतः कस्यापि विषयस्य पूर्वं तत्र शिक्षा इति शब्दस्य योगः भवति। शिक्षा मनोविज्ञानं, शिक्षा समाजशास्त्रं, शिक्षा दर्शनम्, एवं अस्माकं प्रत्येकस्य शास्त्रस्य शिक्षा मनोविज्ञानम् इत्यपि, एवं प्रत्येकस्यापि विशिष्टस्य शास्त्रस्य पूर्वं अस्माभिः शिक्षा इति शब्द योगेन अस्माभिः तत् शास्त्रम् अध्ययनम् अत्र प्रचलति। तर्हि अस्मिन् सन्दर्भे का नाम शिक्षा इति बहुवारम् अस्माभिः श्रावम् अस्माभिः बुध्यते यत् या च आजीवन प्रक्रिया भवति, यया बालकस्य अथवा छात्रस्य अथवा व्यक्तिविशेषस्य विशिष्य सर्वांगीण विकासस्य अत्र अयम् आशयः बौद्धिक, मानसिक, शारीरिक रीत्या यस्य च विकासः भवति, तादृशः विकास संपादने या च प्रक्रिया भवति, सा च क्रिया शिक्षया संपाद्यते, संपत्स्यते इति अस्माभिः अंगीक्रियते। स च अर्थः शिक्षायाः। तर्हि तादृशस्य अर्थस्य सत्त्वे शिक्षां विना इतोपि एकं वक्तुं शक्यते। अत्र कस्यापि समाजस्य अथवा राष्ट्रस्य, देशस्य, ग्रामस्य वा भवतु, विश्वविद्यालयस्य वा भवतु, विकासं यदि वयम् इच्छामः तत्र कारणभूता भवति शिक्षा एव। शिक्षां विना अस्माभिः समाजस्य, देशस्य, राष्ट्रस्य विकासम् अपि ऊहामपि कर्तुं न शक्नुमः। यतोहि शिक्षा द्वारा एव एतादृश विकासः, एतादृश सम्पन्नता, एतादृश व्यवहारशैली अस्माभिः प्राप्तुं शक्येत। तर्हि तादृश गुणपूर्णयुता शिक्षा या अस्ति, तया सह अस्माभिः सम्बन्धः नितरां जीवने भवत्येव। तर्हि अस्माभिः उच्यते अपि प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते इति। प्रयोजनम् अनुद्दिश्य मन्दः अपि किमपि न करोति इति अस्माकं शास्त्रेषु सुभाषितरत्नभाण्डागारे उक्तवाक्यं वर्तते। एवं महाभाष्ये अपि अस्माभिः प्रयोजनानां महाभाष्ये अपि व्याकरणशास्त्रस्य प्रयोजनं किम् इति सन्दर्भे अपि मन्दोऽपि न प्रवर्तते इति एकम् एतत् वाक्यम् अस्माभिः स्मर्यते एव। तर्हि कस्यापि कार्यस्य, कस्यापि विशिष्टस्य व्यक्तिविशेषस्य वा कार्यं सः करोति नाम, तर्हि तस्य कश्चन उद्देश्यं तु अवश्यं भवत्येव। तर्हि उद्देश्यं विना तु कार्यं न भवति। एवमेव अस्माभिः ज्ञानपरम्परायां वा भवतु, राष्ट्रियशिक्षानीतौ वा भवतु, अस्माकं शिक्षणप्रक्रिया वा भवतु, शिक्षाप्रक्रिया भवतु, तस्यां प्रक्रियायाम् अवश्यमेव उद्देश्यानि तु भवन्त्येव। उद्देश्यानां विना कार्यम् अथवा प्रक्रिया तु न भवत्येव। तर्हि यदि वयं परिशीलयामः आधुनिकसमाजस्य शिक्षा प्रक्रिया या वर्तते सम्प्रति 2020 राष्ट्रीय शिक्षा नीति 2020 आगमनात् पूर्वपर्यन्तं या अस्माभिः उपयुक्त आसीत् राष्ट्रीय शिक्षा नीति, तस्यां शिक्षा नीतौ अथवा शिक्षा प्रक्रियायां वा भवतु, भारतीय शिक्षा प्रक्रियायां वा भवतु, वैदिककाले या शिक्षा प्रक्रिया आसीत् तां तु वयं अनन्तरं चर्चां कुर्मः एव। तथापि नाम आधुनिक भारतं यद् वयं वदामः, आधुनिक भारतीय शिक्षा प्रक्रियायां तेषाम् उद्देश्यानां यदि विहङ्गवीक्षणं यदि वयं कर्तुम् इच्छामः, तर्हि सर्वेपि एकेन वाक्येन समापयन्ति यत् वदन्ति खलु वयम् अस्माभिः अद्यत्वे तावत् शिक्षायाः उद्देश्यं नाम उद्योगप्राप्तिः, आजीविकाप्राप्तिः इत्येव निर्धारणं जातमिति। तथापि ये च नीतीनां निर्धारणं कुर्वन्ति, ये च समितीनाम् आयोगेषु कार्यं कुर्वन्ति, किमुच्यते रिपोर्ट्स् इत्यादिकं समर्पणं कुर्वन्ति, तेषाम् अभिमते, तेषां बुद्धौ अन्यविध उद्देश्यानि एव भवन्ति। तेषाम् अथवा पाठ्यक्रमाणां संरचनामपि कुर्वन्ति, तेषां
पाठ्यक्रमाणां संरचनासु अपि उद्देशानाम् अनुगुणमेव ते पाठ्यक्रमस्य संरचनां कुर्वन्ति। यथा माध्यमिकस्तरीय पाठ्यक्रमस्य संरचनार्थं NCF 2005 नेशनल करिकुलम फ्रेमवर्क इति 2005 इति यत् वर्तते तत् माध्यमिकस्तरीयनिमित्तम्। एवमेव राष्ट्रीय शिक्षा एवमेव NCF TE 2009 इति एकं वर्तते, अध्यापकशिक्षायाः पाठ्यचर्यायाः रूपरेखायाः निर्माणं कृतं वर्तते। तर्हि तेषामपि उद्देश्यानि भवन्ति, यदा यदा समाजे अपेक्षाः समुद्भवन्ति तदनुगुणं तस्य अपेक्षानाम् अनुगुणम् अपेक्षानां पूर्त्यर्थम् अस्माभिः नूतनतथ्यानां, नूतनसिद्धान्तानां, नूतनप्रविधीनाम् उपयोगपुरस्सरं शिक्षायाः विकासः जायते। तर्हि समाजं यम् इच्छति, समाजे याः अपेक्षाः समुद्भवन्ति तासाम् अपेक्षानां सम्पूर्त्यर्थं शिक्षा प्रक्रिया अपि परिवर्तिता करणीया भवत्येव। तर्हि एवं समाजं परिशील्य, समाजं दृष्ट्वा नीतीनाम् आयोगानां निर्माणम् अपि भवति। तर्हि वयम् एवं सामान्यतया हास्यार्थं वयं वक्तुं शक्नुमः, साम्प्रतिकयुगे आधुनिकभारते यद्यपि सर्वेपि पठन्ति, विद्यालयं गच्छन्ति, किमर्थं पठन्ति, किमर्थम् अध्ययनं कुर्वन्ति इति बालाः अपि न जानन्ति। ते तु केवलम् अस्माभिः वक्तुं शक्यते ते उद्योगार्थं फस्ट् रैङ्क् प्राप्नोमि, उत्तम उद्योगं प्राप्नोमि इति वदन्ति इति वयं वदामः। परन्तु एतत् समाजे विद्यमान अशिक्षिताः वदन्ति चेत् वयम् अङ्गीकारं कर्तुं शक्नुमः। यदुद्देश्यमस्ति शिक्षायाः उद्देश्यपूर्त्यर्थं यादृशं यमभिलक्ष्य उद्देशान् निर्धारणं, यमभिलक्ष्य पाठ्यक्रमस्य निर्माणं, यदभिलक्ष्य पाठ्यचर्यायाः निर्माणं कृतं वर्तते, तस्य यदि वयम् उद्देश्यं परिशीलयामः तर्हि अवश्यमेव शिक्षायाः अत्यद्भुत उद्देशानाम् आविर्भावः अथवा प्रकाशयितुम् अस्माभिः शक्येत। वयं यदि शिक्षाक्षेत्रे भवामः, अध्यापनक्षेत्रे भवामः, एतादृश आयोगानाम् अध्ययनं कुर्मः, शिक्षानीतेः अध्ययनं कुर्मः, तथापि यदि वयमपि तादृशवचनानि वदामः तर्हि हास्यास्पदमेव भवति। भवतु नाम समाजे छात्राणां, बालानाम्, अभिभावकानां तथा स्थितिः वर्तते, उद्योगप्राप्तिः इति तेषाम् अभिमतं वर्तते, परन्तु उद्देश्यानां शिक्षायाः भारतीयसर्वकारस्य वा भारतीय शिक्षणप्रक्रियायां वा उद्देश्यानां तथा निर्धारणं नास्ति। उद्योगप्राप्तिः इति कौशलसम्पादनं वर्तते। तर्हि तानि उद्देशानि कीदृशानि इति वयं परिशीलयामश्चेत् अस्माकं पुरतः वैयक्तिक उद्देश्यानि, सामाजिक उद्देश्यानि, राष्ट्रीय उद्देश्यानि इति इतोपि बहुप्रकारक उद्देशानां वयम् आवलिं वयं वक्तुं शक्नुमः। तथापि विशिष्य वैयक्तिक उद्देश्यानि, सामाजिक उद्देश्यानि, राष्ट्रीय उद्देश्यानि इति वयम् आधुनिक भारतीय शिक्षा प्रक्रियायां विद्यमान शिक्षा उद्देश्यानां विषये अस्माभिः चर्चा कर्तुं शक्यते। एवं सत्वे आधुनिक समाजे यथा वैयक्तिकम् इति उक्तं खलु, तर्हि वयं तत्रैव स्थितवन्तः। अग्रे सामाजिकं, राष्ट्रीयं यद्वर्तते तावत्पर्यन्तम् अस्माभिः न गम्यते। यथा प्राचीनपरम्परायाम् अस्माकं ऋषिमुनिपरम्परायां यथा वर्तते पुरुषार्थचतुष्टयम् इति, धर्म अर्थ काम मोक्ष इति, अस्माभिः चतुर्णां पुरुषार्थानां क्रममेव त्यक्त्वा मध्यस्थात् अस्माकं यथा नाम सौकर्यं तथा अर्थं कामम् उभयं स्वीकृतम्, उभयं त्यक्तम्। तर्हि यथा तत्र कृतं वर्तते तद्वदेव भारतीयसर्वकारं वा भवतु, शिक्षणप्रक्रिया भवतु, शिक्षाप्रक्रिया भवतु, तस्यां प्रक्रियायाम् उद्देश्यानां सुव्यवस्थितं वर्तते, परं क्रियान्वयने अपि भवति। परं यथा अस्माभिः स्वीक्रियते तदनु कहते हैं जिसके आंखें पीले होते हैं उसको सब पीला पीला दिखता है, उच्यते हिंदी भाषायां। जिसको पीलिया हो जाता है तो उसको पीला ही दिखता है। तो अस्माकं दृष्टिः अपि तथा भवेत् अस्माकं शिक्षा प्रक्रियायां, तर्हि अस्माभिः एतत् सर्वमपि द्रष्टुं शक्यते। परन्तु यद्यपि उद्देश्यानां निर्धारणं, कल्पनं, प्रकल्पनं पाठ्यचर्यायां, पाठ्यक्रमेषु वर्तते, तथापि क्रियान्वयनं कुत्र वर्तते इति संशयः। क्रियान्वयनस्य अभावः नाम सर्वेपि इच्छन्ति, व्हाइट कॉलर जॉब अपेक्षते एव सर्वेषां कृते। अद्यत्वे कौशलयुक्त जीवनं यापयितुं न इच्छन्ति। यथा प्राचीनसमाजे अस्माभिः ग्रामेषु वर्तते, प्रत्येकस्य परिवारस्य एकं विशिष्टं कौशलं भवति स्म। कश्चन रजकः भवति, कश्चन क्षुरकः भवति, कश्चन सीवकः भवति, सीवयति। एवं भिन्न भिन्न प्रकारक कुंभकारः भवति।
तर्हि एतेषां सर्वेषां कौशलानां तेषु तेषु समाजेषु अथवा तेषु तेषु गृहेषु परिवारेषु भवति स्म। तर्हि तेषां तेषां कौशलानाम् आसीत् व्यवस्था। तर्हि तेषां कौशलानाम् आधारेण जीवनयापनम् आसीत् अस्माकं। परन्तु साम्प्रतिकयुगे तथा नास्ति। मम पुत्रः कथं वा किं वा किमर्थं वा सः कुम्भं निर्म्येत, सः किमर्थं क्षुरकार्यं कुर्यात्, सः सोऽपि किञ्चित् अध्ययनं कुर्यात्। अध्ययनं सर्वेपि कुर्युः एव। किमर्थं? धर्मार्थकाममोक्ष इति सिद्धान्तप्रतिपादनार्थम् अथवा धर्मार्थकाममोक्ष इति अस्माकं या परम्परा वर्तते तन्निमित्तं मोक्षसाधकं शिक्षा, मोक्षसाधनार्थं विद्या इति या परम्परा अस्माकम् आसीत्, यदि वयं सम्प्रति आधुनिकयुगे वयं यदि वदामः, कोऽपि न शृणोति अस्माकं वचनम्। अतः मोक्षं प्रति मोक्षप्राप्त्यर्थं विद्यायाः अर्जनं भवतु इत्यादि वयं वदामश्चेत् कः शृणोति अस्माकं? तर्हि यद् अपेक्षते, यस्य अपेक्षा वर्तते समाजे, तस्य पूर्तिः वयं मनोविज्ञानशास्त्रे अपि वयं वदामः। कदाचित् परिशीलनं भवति चेत् वयं ज्ञातुं शक्नुमः। आदौ स्वस्य उदरपूर्तिः भवेत्, आदौ स्वस्य उदरपूर्तिः भवेत्। अनन्तरं कस्यचित् अन्यस्य अस्माभिः किमुच्यते उदरपूर्तिविषये चिन्तनं कर्तुं शक्यते। स्वस्य एव उदरपूर्तिः यावत्पर्यन्तं न भवति, स्वयमेव बुभुक्षया पीडिता भवति, तर्हि अन्यस्य कथं वा अहं सहायं कर्तुं शक्नोमि इति यथा वर्तते, एवमेव अस्माकं उदाहरणार्थम् अस्माभिः वक्तुं शक्यते, वयं वक्तुं शक्नुमः। वायुविहारे यदा वयं वायुयानं प्रति यदा वयं गच्छामः, तदानीं एर् होस्ट्रेस् या भवति सा आदौ अस्माकं कृते कश्चित् सावधान सूचनानां अनौन्स्मेण्ट् भवति। तत्र सा वदति, आदौ भवान् स्वकीयं मास्क् स्थापयतु। नाम यदा वायु आक्सिजन् लेवल्स् न्यूनं भवति, प्राणवायोः लेवल्स् न्यूनं भवति, तर्हि आदौ भवान् स्वकीयम् आक्सिजन् मास्क् सम्यक् धृत्वा अनन्तरम् अन्यस्मै सहायं करोतु इति वदति। नाम अन्यस्य कृते सहायं करणीयम् इति चिन्तयति चेत् आदौ भवान् जीवितः भवेत् इति अर्थः। तर्हि तद्वत् सम्प्रति साम्प्रतिकयुगे अपि वयं मोक्षं प्रति गच्छन्तु इति वयं यदि वदामः, तर्हि ततः पूर्वं किञ्चित् भोजनमपि भवेत्, जीविका भवेत्, तस्य जीवनम् अपेक्षते। तदर्थं किं? तर्हि वयं तत्रैव स्थगितवन्तः। अस्माकं जीवनस्य प्रथमचरणसोपाने एव अस्माकं लक्ष्यम्, अस्माकं सर्वमपि तत्रैव वर्तते। तर्हि वस्तुतः शिक्षा प्रक्रिया अथवा शिक्षायां भारतीयशिक्षायाम् अपि प्राचीन शिक्षानीतौ वा भवतु, आयोगेषु वा भवतु, पाठ्यक्रमेषु कस्यापि कक्षायाः एकं पाठ्यपुस्तकम् अस्माभिः स्वीकृत्य पश्यामश्चेदपि, भाषा पाठ्यपुस्तकं 6th 7th 8th यत्किमपि स्वीकुर्वन्तु, तत्र एकं कमपि पाठं वयं पठामश्चेत् तत्र अवश्यमेव भवन्तः राष्ट्रीय उद्देशानां प्राप्तिं भवन्तः ज्ञातुं शक्नुवन्ति, सामाजिक उद्देशानि भवन्ति, धार्मिक उद्देशानि तत्र भवन्ति, सर्वप्रकारक उद्देशानां निर्धारणं प्रकल्पनं तत्र पाठेषु विशिष्य पाठं मनसि निधाय ते कुर्वन्ति। यथा यदि दक्षिणभारतीयछात्राः पठन्ति एतत् पुस्तकं, तर्हि कथं तेषां पर्यावरण प्रादेशिक सम्बद्ध उद्देशानाम् आविर्भावः तत्र भवेयुः इति निक्षेपयन्ति, तथा ते व्यवस्थां कुर्वन्ति पाठ्यपुस्तकानां निर्माणसन्दर्भे अपि। तर्हि एतावत् महत् कष्टेन यदि एकस्य पाठस्य निर्माणम् अस्माकम् अधिकारिणः अथवा अस्माकं शिक्षाविदः कुर्वन्ति, तर्हि वयं कथं वा वदामः अस्माकं शिक्षायां तथा उद्देशानाम् अभावः वर्तते इति। क्रियान्वयनं कः वा कुर्यात्? उपदेशं सर्वेपि यच्छन्ति, उपदेशं परेषां खलु। तर्हि उपदेशं केवलम् अन्येषां कृते इति वयं चिन्तयामः, वयं स्वयं किं कुर्वन्तः स्मः इत्यपि अस्माभिः अभिज्ञेयं भवति किञ्चित्। तर्हि एवं शिक्षायाः उद्देशानि तु बहु प्रकारकाणि भवन्ति। यद्यपि यथा अस्माभिः उक्तं श्रुतं च, अस्माकं सम्प्रति विद्यमान राष्ट्रीय शिक्षानीतौ वा भवतु, प्राक्तन राष्ट्रीय शिक्षानीतौ वा भवतु, तथापि समये समये यदि वयं स्मरामः, प्राक्तनं स्मरामः, अद्यतनं स्मरामः, अनयोर्मध्ये विद्यमान दूरीकृत्य यदि वयं सामञ्जस्यं सम्पादयामः, कथम् आसीत्, किम् आसीत्, कथम् अस्माकं परम्परा वर्तते, का स्थितिरासीत् अस्माकं, कथम् अस्माकं भोजनव्यवस्था आसीत्, एवं प्रत्येकम् अंशं वयं स्मरन्तः यदि वयं साम्प्रतिकयुगे विद्यमान आधुनिकं
उदाहरणार्थं वयं वक्तुं शक्नुमः, यदा दीपः आसीत्, प्रकाशार्थम् अस्माभिः दीपं ज्वालयामः प्राक्तनकाले, यदा विद्युत् नासीत्। तस्य क्रमशः विकासः जातः। ततः परं दण्डदीपम् आगतं, ट्यूब्लैट् आगतम्, इदानीम् LED वदन्ति, यत्किमपि प्रकारकाः आगतानि। तर्हि भिन्नभिन्नप्रकार वैद्युतीययन्त्राणि, वैद्युतीयदण्डदीपाः अस्माभिः प्राप्नुमः सम्प्रति। परं यदि प्रथमं यः दीपस्य आविर्भावं कृतवान् अथवा दण्डदीपस्य आविर्भावं कृतवान्, ततः परं तस्य निरोधं यदि भवति स्म, अथवा दण्डदीपस्य निर्माणप्रक्रियां यदि अन्यं वयं न ज्ञापयामः स्म, तर्हि सः ततः परं विद्यमानं न करोति स्म, सः पुनः दीपात् एव आरम्भं करणीयम् आपतति स्म। एवम् अस्माभिरपि भारतीय ज्ञानपरम्परायां, प्राचीनभारतीयपरम्परायां, प्राचीन भारते विद्यमान ज्ञाने, ज्ञानभाण्डागारे विद्यमान ज्ञानस्य यदि वारधिरूपं कृत्वा अस्माभिः आधुनिकसमाजं प्रति न आनयामश्चेत् पुनः वयम् आरम्भात् एव आरम्भनीयम् आपतति, प्रमादः भवितुमर्हति। अतः तादृशप्रमादः यथा न भवेत्, तथा अस्माभिः साम्प्रतिक राष्ट्रीय शिक्षा नीति 2020 द्वारा तादृश वारधिरूपेण अस्माभिः सम्प्रति भारतीय ज्ञान परम्परायाम् अथवा ज्ञान भाण्डागारे विद्यमान ज्ञानराशेः साम्प्रतिक युगे विद्यमान जनाः अपि यथा प्राप्नुयुः, यथा सौकर्यं तेषां भवेत्, तस्य ज्ञानं च अस्माकं स्यात् अवश्यमेव इति यथा वक्तुं शक्नुमः, तथा अस्माभिः राष्ट्रीय शिक्षा नीति 2020 कार्यं करोति इति नास्ति संशयः। तर्हि कीदृशस्य ज्ञानस्य आविर्भावः सम्प्रति अपेक्षते? पुनः किमुच्यते, अनुसन्धानम् अपेक्षते। शोधनम्, अनुसन्धानं नाम कृतस्य शोधस्य पुनः नूतनतथ्यानाम् आरम्भः इति। पुनः नूतन इदं नूतनम् इति न, कृतस्य कार्यस्य पुनः नूतनतया क्रियते एव। तर्हि वारं वारं रीसर्च् इति अतः उच्यते। तर्हि सर्च् क्रियते, परन्तु तत्र पुनः पौनः पुन्येन क्रियते इत्यतः खलु। तर्हि तादृशम् अस्माकं वर्तते। वयं नित्यं बहुवारम् अस्माभिः श्रूयते अपि, भगवद्गीतां यमभिलक्ष्य यमुद्दिश्य अस्माभिः पठ्यते, ततः तस्य प्रश्नस्य उत्तरं ततः प्राप्तुं शक्नुमः इति। तर्हि तथा यदि शास्त्रं, तथा यदि अस्माकं सम्पत् वर्तते, तर्हि अवश्यमेव अस्माकं सर्वेषां समस्यायाः दूरीकरणं भवितुम् अर्हति। कथं छात्राणां व्यवहारः भवितव्यं, कथं किं यदि वयं वदामः उत्तमव्यक्तित्वस्य निर्माणं यदि अपेक्षते, व्यवहारस्य निर्माणं कर्तुं यदि वयम् इच्छामः, किम् अस्माभिः योगशास्त्रे विद्यमान अंशानाम् आधारेण किम् अस्माभिः कर्तुं न शक्यते, उत्तमव्यवहारः अपेक्षते। तर्हि अस्माभिः किम् अस्तेयम् इति वर्तते तत्र। एवमेव प्राणायाम, धृतिक्षमा, दमोस्तेयम् इत्यादिकं वर्तते। धृतिः, क्षमा, एतादृश सर्वेषामपि अंशानां यदि वयं पालनं कुर्मः, अवश्यमेव उत्तमव्यक्तित्वम्, उत्तमव्यवहारं वयं सम्पादयितुं शक्नुमः। कस्यापि अन्यस्य वस्तुविशेषम् मम नास्ति, परकीयं चेत् परकीयमेव, परद्रव्येषु लोष्टवत् यस्य आचरणं भवति, स तु उत्तमव्यवहारः सम्पादयति एव। तर्हि एतादृश ज्ञानभाण्डागारं विद्यमानम् अस्माकं भारतीयसम्पत् यद्वर्तते, ततः अस्माभिः वारधिं कृत्वा राष्ट्रीयशिक्षानीतिद्वारा साम्प्रतिकसमाजे, आधुनिकसमाजे यथा अपेक्षते यदि वयं अस्माकं भोजनव्यवस्थां पश्यामः, प्राचीनकाले रोटिका निर्माणं भवति, किञ्चित् स्थालिका भवति स्म, तत्र स्थापयन्ति, अथवा हस्ते अपि नीत्वा वयं ग्रामेषु भोजनं कर्तुं शक्नुमः। एकं रोटिकाम् एकाम् अस्माभिः एकस्मिन् हस्ते एकं कटोरी इति उच्यते खलु, दाल ले लिया तो ठीक, नहीं तो कोई दिक्कत ही नहीं, एवं कर लिया, हो गया, चला, हो गया, हाथ में ही सब कुछ काम हो जाता था। अस्माकम् आंध्र प्रदेशे तावत् ये ग्रामीण जनाः अथवा ये कृषि कार्यं कुर्वन्ति, ते अत्र विशिष्य ओदनस्य उपयोगं कुर्वन्ति भोजनार्थं। ते हस्तेन एव पिबन्ति स्म, तस्य पानं कुर्वन्ति, तथा व्यवस्था आसीत्। परन्तु सम्प्रति वयं हस्ते दद्मश्चेत् सोऽपि न पिबति, दानमपि नास्ति तथा। तर्हि परोसने का तरीका बदल गया है। भोजन वही है, पर परोसने का तरीका बदला। तादृशमेव भोजनं ये कृषकाः कुर्वन्ति स्म, तस्य इदानीं स्टाल् माध्यमेन, चषकमाध्यमेन सर्वे विक्रयणं कुर्वन्ति सम्प्रति। जनाः अपि इच्छया
स्वेच्छया गत्वा समीचीनं भोजनं पौष्टिकम् आहारं वर्तते स्वीकरणीयमेव इति। तर्हि यत् जो परोसने का तरीका किमुच्यते अस्माभिः परिवेशनस्य पद्धति परिवर्तिता वर्तते। तर्हि प्राचीनज्ञानपरम्परायां विद्यमाना राशेः अपि साम्प्रतिक आधुनिकसमाजे विद्यमान शिक्षाप्रक्रियायां परिवेशनपद्धतिं वयं यदि परिवर्तनं कुर्मः तर्हि अवश्यमेव भवति इति मनसि निधाय अद्यत्वे विद्यमान राष्ट्रीयशिक्षानीति 2020 द्वारा एतादृश उद्देशानां पूर्त्यर्थं राष्ट्रीयशिक्षानीतौ कल्पना कृता वर्तते। तस्मिन् किमुच्यते योजनमपि कृतं वर्तते। तर्हि प्राचीन ज्ञानपरम्परायां कीदृश उद्देशानि आसीत् इति वयं यदि परिशीलयामश्चेत् ज्ञानप्राप्तिः, मोक्षप्राप्तिः, धर्माचरणं, सामाजिककर्तव्यानां निर्वहनं, ऋणत्रयस्य सिद्धान्तः इत्यादि इत्यादि बहुप्रकार यदि आवलिं वयं पश्यामश्चेत् बहुप्रकारकाणि उद्देश्यानि अस्माभिः द्रष्टुं शक्यन्ते अत्र। तथापि ज्ञानप्राप्तिः भारतीय दर्शने ज्ञानं तृतीयनेत्रत्वेन प्रतिपादयन्ति स्म। यथा ज्ञानं तृतीयं मनुजस्य नेत्रम् इति वर्णितमपि वर्तते अस्माकं शास्त्रेषु। वैदिकदर्शने अपि ज्ञानस्य विषये वर्णितमस्ति। यथा सत्यं ज्ञानम् अनन्तं ब्रह्म इति ज्ञानम् आश्रित्य एव मनुष्यः दैवत्वम् अधिगच्छति इति अस्माकं ज्ञानप्राप्ति इति उद्देश्यं सूचयति। नाम ज्ञानं विना दैवत्वं प्राप्तुमपि न शक्यते, तादृशम् उद्देश्यम् आसीत् अस्माकं प्राचीनपरम्परायाम्। अथवा एकः कश्चन जनः अस्माकं कृते सहायं करोति चेत् वयं झटिति तस्मै धन्यवादः महोदय इति वदामः, सामान्यं सहायं करोति चेत्। परं यः अस्माकं कृते एतादृश जीवनं दत्तवान्, एतादृश सुन्दरं जीवनम् अस्माकं कृते दत्तवान्, तं वयं विस्मरामश्चेत् कथं कार्यं चलति। अतः तादृशस्य प्राप्तिः यथा भवेत् तस्मै धन्यवादकथनस्य अपेक्षा नास्ति, तस्य विषये चिन्तनं वा कुर्मश्चेदपि पर्याप्तमिति। तर्हि तादृशस्य चिन्तनं कर्तुं ज्ञानस्य अपेक्षा वर्तते, तदर्थम् अध्ययनम् अध्यापनं चलति स्म। तर्हि तथा अस्माकं ज्ञानप्राप्तिः इति एकम् उद्देश्यम् आसीत् इति वयं वक्तुं शक्नुमः। एवमेव मोक्षप्राप्तिः वैदिककाले धर्मार्थकाममोक्षेति चतुर्वर्गाणाम् अपि अवधारणा प्रचलिता आसीत् इति। एवं एतेषु चतुर्वर्गेषु मुख्यं मोक्षप्राप्तिः शिक्षायाः उद्देश्यम् आसीत्। एवं शिक्षायाः कृते विद्या पदं बहुधा प्रयुक्तम् आसीत्। परं सा विद्या या विमुक्तये इति उच्यते स्म शास्त्रेषु वेदेषु अस्माभिः श्रूयते एव इति। वैदिककालीन शिक्षायाः स्पष्टम् उद्देश्यम् आसीत् या विद्या विमुक्तये इति, सा विद्या या विमुक्तये इति। तर्हि वैदिकवाङ्मये विविध प्रसंगेषु मोक्षप्राप्तेः उपायाः प्रदर्शिताः वर्तन्ते। जीवन्मुक्तः, विदेहमुक्तश्चेति मुक्तेः अवस्थाद्वयं वेदान्ते निरूपितमस्ति। एवं च यः जीवनमुक्तः भवति सः जन्मबन्धनात् मुक्तः भवति इति अस्माकं अवधारणा वर्तते। यः ब्रह्मज्ञः सैव मोक्षप्राप्तये अर्हः। ब्रह्मज्ञः नाम ज्ञानं, तस्य ज्ञानं वर्तते इत्यर्थः। ब्रह्मज्ञानं सर्वासां विद्यानां सारभूतं भवति। यथोक्तं महाभारते अपि उक्तं यथा ब्रह्मैव विद्वांसस्तेन अभ्येति सर्वं नान्यः पन्थाः अयनाय विद्यते इति महाभारतवचनं वर्तते। एवं एकं मोक्षप्राप्तिः इति प्रकारकम् एकम् उद्देश्यमपि अस्माभिः भारतीयज्ञानपरम्परायां वर्तते इति वक्तुं शक्नुमः। एवं धर्माचरणम् अस्माकं यदि वयं भारतीयज्ञानपरम्परां वयं परिशीलयितुम् इच्छामः, वैदिकज्ञानं विहाय नान्यत् किमपि वर्तते, तत् पर्याप्तं। तस्य नामस्मरणमेव अस्माकं कृते पर्याप्तं। तस्य नामस्मरणेन एव अस्माभिः मोक्षप्राप्तिः कदाचित् भवति। यथा अस्माकं शिवाष्टकं यदा वयं पठामः, तत्र प्रातः सायं पठेन्नरः जन्मसंसबन्धनात् इति यः मोक्षं प्राप्नोति इति वदति, तद्वत् केवलं पठनं कुर्मः, मन्त्राणाम् उच्चारणमाध्यमेनैव अस्माभिः मोक्षं प्राप्तुं शक्यते, शिवस्य कटाक्षसिद्धिः भवति इति यथा उच्यते खलु, तद्वत् वयं केवलं मोक्षप्राप्तिः नाम अद्यत्वे भगवन्तं यदि स्मरामः तर्हि पर्याप्तमिति उच्यते। तर्हि तथा अस्माभिः धर्मानुप्रणीता आसीत् इति प्रतिपादितं मनुस्मृतौ अपि वर्तते। यथा धृतिः, क्षमा, दमोस्तेयं, शौचमिन्द्रिय निग्रह,
धीर्विद्या सत्यमक्रोधो दशकं धर्मलक्षणम् इति अस्माकं मनुस्मृतौ अपि वर्तते। तर्हि यथा अहं पूर्वमपि उक्तवान्, योगशास्त्रे अपि यदि व्यक्तित्वस्य व्यवहारस्य निर्माणार्थं यदि अपेक्षते धृति, क्षमा, दमः, अस्तेयं, शौचम्, इन्द्रिय निग्रहम् इति, शौचं पवित्रता, आंतरिक पवित्रता, बाह्य पवित्रता च यदि वर्तते तर्हि किम् अस्माकं व्यवहारः समीचीनः न भवति। तदर्थं किं मनोवैज्ञानिकशास्त्रस्य अपेक्षा वर्तते वा? न। तर्हि अस्माकं व्यवहारः एवं भवतु इति अस्माकं शास्त्रं वदति। तर्हि शौचं शुद्धता भवेत्, शारीरिक शौचं भवेत्, मानसिक शौचं भवेत्, बौद्धिक शौचं भवेत्, तर्हि अस्माकं व्यवहारोऽपि उत्तमं भवति इति अस्माकम् उद्देश्यम् आसीत्, शिक्षायाः उद्देश्यं तथा आसीत्। एवमेव धारणात् धर्म इत्याहुः, धर्मो धारयते प्रजः, यस्मात् धारण संयुक्तः स धर्म इति निश्चयः इति महाभारतवचनम् अयमपि। तर्हि एवम् अस्माकं धर्माचरणं करणीयम् इति अस्माकम् आसीत् उद्देश्यं, शिक्षायाः उद्देश्यम् आसीत्। एवं सामाजिककर्तव्यानां निर्वहणम्, अद्यत्वे यथा MLA MP इत्यादीनां समाजे निर्माणम् अस्माभिः पश्यामः, तथापि तादृश अस्माकं प्राचीनकाले अपि तथा व्यवस्था काचित् आसीत् समाजविषये। न केवलं MLA MPs एव न, ऋषिमुनयः अपि अस्माकं समाजस्य विषये बहुचिन्तकाः, ते एव अस्माकं सामाजिक वेत्तारः इति अस्माभिः वक्तुं शक्यते। तर्हि सामाजिक कर्तव्यानां निर्वहणं कथम् आसीत् इति, सामाजिक कर्तव्येषु सामाजिक नियमाः, रीतयः, रूढयः, व्यवहाराः, भावाः, संस्कारादयः अन्तर्भवन्ति। एतेषां पालनार्थं, एतादृश सर्वेषामपि अंशानां परिपालनार्थं शिक्षया जनमनसि आग्रहः उत्पादनीयः। नाम रीतयः, सम्प्रदायः, संस्कृतिः इत्येतेषां सर्वेषामपि यदि परिपालनं कर्तव्यं तर्हि शिक्षा अपेक्षते एव। तया विना तु सम्पादितुं न शक्यते एव। अत एव वैदिककाले सामाजिकस्थितिः सुदृढा, सुसङ्घटिता, सुव्यवस्थिता, सुशोभिता च आसीत् इति वक्तुम् अस्माभिः शक्यते इति। एवं सामाजिकस्थितिः एवमेव अस्माभिः वक्तुं शक्यते। ऋणत्रयस्य सिद्धान्तः इति अपि अस्माभिः वक्तुं शक्नुमः, उच्यते, वक्तुं शक्नुमः अपि। यथा पितृऋणम् एवं आचार्यऋणम् इत्यादि अस्माभिः उच्यते एव ऋणत्रयस्य सन्दर्भेषु अस्माभिः। तर्हि ऋणत्रयं नाम देवऋणं, पितृऋणं, ऋषिऋणम् इत्यादिकम् अस्माभिः उच्यते। ऋणस्य परिशोधार्थं मानवः विविधकर्तव्यानां पालनं करोति। देवऋण परिशोधनार्थम् अपि यज्ञादिकरणं, यदि देवस्य ऋणम् अस्माभिः अपनयनं कर्तव्यम् इति चिन्तयामः तर्हि यज्ञयागादिकं करणीयम् इति अस्माकम् उद्देश्यम्। ऋषिऋणं परिशोधनार्थं ब्रह्मचर्यादि व्रतपरिपालनं करणीयम् इति। विविधशास्त्रादीनाम् अध्ययनं च करणीयम्। पितृऋण परिशोधनार्थं गृहस्थाश्रमे प्रविश्य सन्तानसन्ततीनां लालनपालनेन अस्माभिः किं तेषां योग्यत्वसम्पादनस्य च आवश्यकता वरीवर्तते। तेन एव ऋणत्रयस्यापि किमुच्यते परिशोधनम् अस्माभिः कर्तुं शक्यते इति अस्माभिः वक्तुं शक्यते। तर्हि तादृशम् उद्देश्यम् अस्माभिः ऋणत्रयस्यापि परिशोधनार्थम् अस्माकं शिक्षाव्यवस्था आसीत्। ब्रह्मचर्यस्य परिपालनेन अस्माकं पितृऋणस्य न केवलं ब्रह्मचर्यपरिपालनेन, ब्रह्मचर्याश्रमप्रवेशात् परम् अस्माभिः तत् समाप्य परिसमाप्य ततः परं विद्यमानं गृहस्थाश्रमं प्रविश्य तत्र सन्तानोत्पत्ति लालनपालनादिकं कुर्वन्तः ततः परम् अस्माभिः पितृऋणस्य विमोचनं परिशोधनं कर्तुं शक्नुमः इति अत्र अस्माकम् उद्देश्यमेकमपि वर्तते। एवमेव बुद्धेः परिष्कारः, बौद्धिकविकासश्च अस्माकम् उद्देश्यं प्राचीनज्ञानपरम्परायां वयं वक्तुं शक्नुमः। वर्धयो न ज्योतियैनं महते सौभागाय संशितिं चित् सन्तरं शिशाधि इति अथर्ववेदवाक्यं वर्तते। व्यक्तेः बुद्धिविकाससम्पादनं, तस्य परिष्करणं, तस्य तीक्ष्णता सम्पादनम्, एवमेव प्रोन्नयनम् अर्थात् जीवनस्य सर्वाङ्गीणविकाससम्पादनम् इति अथर्ववेदकथनानुसारं शिक्षोद्देश्यं भवति। तर्हि एवम् अस्माकं जीवनं भवतु। बुद्धेः प्रकाशः, परिष्कारः, तस्य परिपक्वता सम्पादनमपि एकमेकम् अस्माकम् उद्देश्यम् आसीत् इति वक्तुं न शक्यते, कदाचित् अस्ति इति वक्तुं वयं इच्छामः। तर्हि जीवनं तपः, आचार, शिक्षा, चरित्र
व्रतं श्रद्धा भक्ति पितृ किमुच्यते ज्येष्ठानाम् आदरः सन्मानम् इत्यादिकम् इत्यादिकं बहुप्रकारकं न केवलं पुस्तकेषु शास्त्रेषु विद्यमानं ज्ञानराशि आधारेण एव उद्देशानां निर्धारणं कल्पनं नासीत् अपितु अस्माकं गुरूणाम् आचार्याणां ऋषीणां मुनीनाम् आचरणम् एव स्वतः एकम् उद्देश्यम् एकं लक्ष्यम् एकं गुणम् एकं उपन्यासवत् अस्माभिः आचरितुं शक्यते यथा तेषाम् आचरणेन अस्माभिः बहु किमपि शिक्षां प्राप्तुं शक्नुमः तेषाम् आचारव्यवहारं पश्यन्तः वयम् अस्माकं जीवनमपि सुचारुरूपेण कर्तुं शक्नुमः इति एवम् अस्माकं प्राचीनज्ञानपरम्परायाम् अथवा प्राचीन विद्यमान सम्पत्सु विद्यमान विषयाणाम् आधारेण अस्माभिः उद्देशानाम् आविर्भावम् उद्देशानां प्रतिपादनं कर्तुं शक्यते। तर्हि सम्प्रति राष्ट्रियशिक्षानीति एतादृश उद्देशानाम् एव वारधिं कृत्वा समाजे विद्यमान शिक्षा व्यवस्थाया वर्तते तस्यां व्यवस्थायाम् उपनिवेशनार्थम् इयं च शिक्षानीति उपकरोति सहकरोति क्रियान्वयनं करोति इत्यपि वयम् अस्माभिः वक्तुं शक्नुमः। कथमिति चेत् भाषामाध्यमेन यदि वयं राष्ट्रियशिक्षानीति 2020 पश्यामः तर्हि सम्प्रति प्राथमिक प्रिपरेटरी लेवल इति एकं वर्तते प्राथमिकस्तरं यद् उच्यते तत्र सम्प्रति इतः पूर्वम् एषा एव भाषा भवतु त्रिभाषा भवतु चतुर्भाषा भवतु एषा भाषा भवतु सा भाषा भवतु इत्यादिकम् इत्यादिकं बहुविधप्रकारकं संशीतिः आसीत्। सम्प्रति तत् किमपि नास्ति। यदि बालः समीचीनरीत्या अवगमनं तस्य भवतु इति वयं चिन्तयामः तर्हि तस्य स्वकीय प्रादेशिकभाषा वा अपि तु मातृभाषा वा भवतु इति उक्तं। तेन किं जातं मातृभाषया यथा सः स्वकीय भावान् अभिव्यक्ति कर्तुं शक्नोति भाषा तु साधनमेव भावाभिव्यक्त्यर्थं साधनं तर्हि साधनरूपा एषा भाषा तर्हि तस्य भावाभिव्यक्त्यर्थम् अथवा तस्य अवगमनं सुगम भवतु इति कारणेन मातृभाषया प्रादेशिकभाषया भवतु इति राष्ट्रियशिक्षानीति वदति। अयमपि उद्देश्यत्वेन अस्माभिः स्वीकर्तुं शक्यते नूतनशिक्षानीति। यतोहि अनेन कारणेन बालेषु विद्यमान वैषम्यं यद् वर्तते कदाचित् एतस्य दूरीकरणं भवितुम् अर्हति। कदाचित् आङ्ग्लभाषाप्रभावेन कदाचित् भाषान्तरप्रभावेन बालः कदाचित् तस्य बुद्धिः भवति परन्तु अवगमनं कष्टं स भाषां न जानाति इत्यतः कष्टमासीत् तस्य। यदा सः भाषाम् अधिगच्छति ततः परं तस्य सः विषयः समाप्तः भवति। तर्हि अध्यापकस्य भाषावगच्छेत् वा बालः अथवा विषयम् अवगच्छेत् वा इति संशयः तस्य। तर्हि इदानीं भाषा तथा चिन्ता नास्ति प्रादेशिकभाषायाम् एव भवतु इति उक्तं। तर्हि अनेन प्राथमिकस्तरीयछात्राणां बालानां अवगमने यः क्लेशः आसीत् सः क्लेशः सम्प्रति निवारितः इति वक्तुं शक्नुमः। एवं भाषाविषये संस्कृतस्यापि बहु निवेशः कृतः। त्रिभाषासूत्रे तत्र पुनः आप्शनल्स् रूपेण नाम कल्पना तथा कृतं वर्तते। राष्ट्रियभाषा भवतु प्रादेशिकभाषा भवतु मातृभाषा भवतु द्वितीयभाषा भवतु तृतीयभाषा भवतु चतुर्थ सांस्कृतिकभाषारूपेणापि भवितुमर्हति एवं तृतीयभाषारूपेणापि भवितुमर्हति द्वितीयभाषारूपेणापि भवितुमर्हति इति त्रिभाषासूत्रस्य किमुच्यते तस्य ट्विस्टिङ्ग् कृत्वा तस्य परिवर्तनं कुर्वन्तः एव न कृतं तथा तस्य स्थापना कृता वर्तते। त्रिभाषासूत्रम् यदि वयं प्राचीनं पश्यामः भाषात्रयम् अतः त्रिभाषासूत्रमिति वयं वक्तुं शक्नुमः। सम्प्रति भाषात्रयं नास्ति तत्र अत्र बहुभाषावादः इति एव अस्माभिः द्रष्टुं शक्यते। राष्ट्रियशिक्षानीति 2020 अपि बहुभाषावादः अपि वर्तते तत्र। नाम बहूनां भाषाणां समावेशः वर्तते शिक्षानीतौ। यदि इच्छति पठितुं शक्नोति यदि न इच्छति न कर्तुं नपि शक्नोति सः तदा अवसरः कल्पितः। नाम अस्माकम् उद्देश्यम् अभिलक्ष्य अस्माकं लक्ष्यप्राप्तिः भवतु इति। तर्हि तथा भाषाकल्पनमपि भाषा न केवलं भाषा न केवलं भाव अभिव्यक्त्यर्थम् इति वयं सम्प्रति अपि वदामश्चेत् न तथा अङ्गीकारः न भवितुमर्हति। यतोहि एकं यदि वयं भाषां पठामः इति चेत् संस्कृतिं पश्यामः संस्कारान् पश्यामः प्राचीनपरम्परां पश्यामः भाषा पाठ्यपुस्तकेषु विद्यमानम् एकां कथां पठामश्चेत् अस्माकं जीवनशैलीं द्रष्टुं शक्नुमः। अस्माकं समाजः कथमासीत् इति इतिहासं द्रष्टुं शक्नुमः। अस्माकं परम्परा कथमासीत् इति वयं
द्रष्टुं शक्नुमः। तथा अस्माकं भाषा पाठ्यपुस्तकानां पाठ्यपुस्तकेषु विद्यमान पाठ्यांशः तथा वर्तते। तर्हि साम्प्रतिककाले यदि भाषा केवलं भावाभिव्यक्तिसाधनं मात्ररूपा इति वयं वदामश्चेत् अस्तु, तत्तु अस्ति एव। तेन सह अहं वदामि, भाषा न केवलं भावाभिव्यक्तिसाधनरूपा अपितु संस्कृति परंपरां संवाहिका भाषा इति वयं वक्तुं शक्नुमः। यदि भाषा शिक्षणं नास्ति विद्यालयेषु, तर्हि कस्मिन् विषये अस्माकं परंपरा एवम् आसीत्, अस्माकं देशः एवम् आसीत्, अस्माकं गौरवम् एवम् आसीत्, अस्माकं पूर्वजाः एवं भवन्ति स्म, एवं कथं कुत्र कस्मिन् विषये अस्माभिः मूल्यानां वा भवतु, धर्मस्य विषये वा भवतु, संस्कृतेः विषयं वा भवतु, परंपरा विषयं वा भवतु, एतेषां विषये कस्मिन् वा विषये अस्माभिः पाठयितुं शक्यते छात्राणां कृते। विशिष्य किमपि अन्यत् नूतनं विषयं आविष्कारः कर्तव्यः भवति। तर्हि एतादृशानां सर्वेषाम् अपि अंशानां सारभूत अंशानाम् अपि सर्वेषाम् अपि धर्मपरकांशानां मूल्यानाम् अथवा अस्माभिः किमुच्यते संस्कृतिः परंपरा, एतत् सर्वमपि सङ्कलितरूपा भवति भाषा। भाषा पाठ्यपुस्तकेषु एव एतादृश अंशाः अवलम्बिताः भवति। किम् एतादृश पाठ्यपुस्तकेषु एतादृशानां पाठ्यपुस्तकानाम् अध्ययनेन किम् अस्माकं उद्देशानां पूर्तिः न भवति? किम् अस्माकं भारतीय परंपरायां विद्यमान ज्ञानराशेः अध्ययनम् एतादृश पाठ्यपुस्तकानाम् अध्ययनेन न भवति वा? भवत्येव अवश्यं। तर्हि तादृशं तथा निर्मान्ति। अहम् इदानीं सम्प्रति आन्ध्रप्रदेशस्थ 20 अङ्कानां कृते कश्चन पाठ्यक्रमः भवति संस्कृतस्य। अत्र केषुचित् विश्वविद्यालयेषु सर्वकारद्वारा एव। तत्र छत्रपति शिवाजी इति कश्चन महापुरुषस्य तत्र वर्तते पाठ्यपुस्तके पाठत्वेन। नाम तत्र संवादः वर्तते। शिवाजी महाराज महोदयः कदाचित् कुत्रचित् समाजे प्रविशति कस्मिंश्चित् ग्रामे। तत्र कश्चन दृष्ट्वा अयं महान् जनः अस्ति इति तस्मिन् तस्य शौर्यं वीरं प्रतापं सर्वमपि वर्णयति। तत्र किं तादृश देशभक्ताः आसन् इति भाषाध्ययनेन न जातं, न ज्ञातम् अस्माभिः। तर्हि किम् अनेन किं राष्ट्रीय भक्ति, राष्ट्रीय चेतना, राष्ट्रीय अभिचेतनायाः अस्माभिः पूर्तिः न जाता वा? तर्हि अवश्यमेव अनेन रूपेण अस्माभिः यदि परिशीलनं क्रियते तर्हि तादृश उद्देशानाम् आविर्भावः वर्तते। तर्हि पाठ्यपुस्तकेषु अवश्यमेव एतादृश राष्ट्रीय अभिचेतनायाः सामाजिक उद्धरणार्थं महापुरुषाणां निर्माणार्थम् अवश्यमेव उद्देशानां निर्माणं पाठ्यपुस्तकेषु वर्तते। तथा करणीयमपि। क्रियान्वयने कदाचित् लोपः भवितुमर्हति, शिक्षा प्रक्रियायां कदापि लोपः न भवति। एवमेव तत्रैव विवेकानन्द महोदयस्यापि सः किं धर्मप्रचारकः नासीत्? तस्य विषये वयम् अध्ययनं कृत्वा किम् अस्माभिः धार्मिक अंशानां ज्ञानं न सम्पादयितुं शक्यते? अवश्यमेव सम्पादयितुं शक्यते इति मम अभिमतं। तर्हि एवम् अस्माभिः उद्देशानां प्राप्तिः शिक्षया पाठ्यपुस्तकेषु एतत् सर्वमपि भाषा पाठ्यपुस्तकेषु एव लभ्यते। अन्यस्मिन् कस्मिन्नपि पाठ्यपुस्तके अस्माभिः द्रष्टुं न शक्यते। तर्हि भाषा पाठ्यपुस्तकं नाम भाषा पाठ्यपुस्तकं न केवलं भाषां शिक्षयति, अपितु अस्माकं भारतीय परंपराम्, अस्माकं भारतीय संप्रदायम्, अस्माकं भारतीय समाजं प्रतिदर्शयति इति वक्तुं संशयः तु कदापि न भवति इति। तादृशस्य विषयस्य अभिनिवेशं करोति राष्ट्रीय शिक्षानीति 2020। तादृशस्य पाठ्यक्रमस्य निर्माणं तथा यथा अस्माकं मोक्षप्राप्तिः, दैवी शक्तौ विश्वासः, अस्माकं धर्माचरणं चेत् दैव मोक्षप्राप्तिः एव। पुनः किं मोक्षप्राप्तिः नाम किमपि अन्यत् किमपि न। साम्प्रतिकयुगे विद्यमान 75 आयु परिमितमेव जीवनमिति उच्यते। 75, 100 तो गया कब का, अभी 75 तक बोलते हैं। कभी आगे कुछ दिनों के बाद लगता है कि हम तो 50 तक 60 तक चलेंगे तो भी लंबी बड़ी बात है। आजकल के समाज में ऐसे भी होता है। तो ये इस एवं अस्माकं वर्तते। तर्हि कुत्र 25 चतुर्वर्णानां यथा निर्माणम् अस्माभिः भारतीय परंपरायां वर्तते। 25 इयर्स ब्रह्मचर्याश्रमं पर्यन्तं, पुनः गृहस्थाश्रमं, पुनः वानप्रस्थं, पुनः सन्यासम् इति। तथा तु नास्ति। सन्यासं तु गतम् इदानीं। सभी सन्यासी हैं ही, रह के भी सन्यासी हैं हम लोग। विरक्त हैं, सशक्त हैं, आसक्त हैं, सब कुछ चलता है आजकल। तर्हि भवतु नाम तत्सर्वं, परम् अस्माकम् उद्देश्यानाम् अभावः कुत्रापि नास्ति। क्रियान्वयने कदाचित् भवितुमर्हति इति राष्ट्रीय शिक्षानीतौ ज्ञानपरम्परायाम् अस्माकं भारतीय सम्प्रदायेषु अपि सर्वत्रापि वर्तते इति कथने
नास्ति संशयः इति मम आशयः। एवं रूपेण अस्माकं भारतीयज्ञानपरम्परायां विद्यमान बहुप्रकारक उद्देश्येषु केचन उद्देशान् कदाचित् अहं वक्तुं शक्नोमि, द्वित्रान् एव अंशान् अहम् उक्तवान्, अत्र प्रतिपादितवान्। तेषाम् आधारेण एव पर्याप्तं। तादृशं किमुच्यते, चावल पके हैं नहीं पके हैं इसको देखने के लिए एक दाना काफी है। तो उस प्रकार से तद्वत् स्थालीपुलाक न्यायेन अस्माभिः वक्तुं शक्यते। एवं यदि प्रकारत्रयम् अथवा उद्देश्यत्रयं यदि अस्माभिः परिशील्यते तर्हि एवं वर्तते। तर्हि किं भारतीयज्ञानपरम्परा कथम् आसीत् इति वयं परिशीलयामश्चेत् एकं जीवनमपि पर्याप्तं न भवति इति। तर्हि तथा अस्माकं जीवनशैली वर्तते, तथा अस्माकं आधुनिकसमाजः यम् इच्छति, सर्वकारः भवतु शिक्षा वा भवतु, तत् दातुं प्रयतते। तर्हि समाजः सम्प्रति उद्योगम् इच्छति, तर्हि शिक्षा एवं अद्य छात्रः एतस्य पाठ्यक्रमस्य समाप्तेः परं किं कुर्यात् सः इति प्रश्नः। तर्हि एतस्य पाठ्यक्रमस्य परिसमाप्तेः परम् अयं च छात्रः एवं कार्यं कर्तुं समर्थः भवितुम् अर्हति इति। तर्हि एवं कुर्वन्तः अपि कौशलयोजना, भारतीयकौशलयोजना अस्ति। तेन किं जायते? कौशलसम्पादनं। भारतीयज्ञानपरम्परायां कौशलानां व्यवहारः, व्यवस्था, उसके लिए कोई अलग से स्कूल्स नहीं होते थे। स्वयं पिता, गुरु, पितृव्यः, माता, मातुलः एवं पश्यन्तः वयं कुर्वन्तः स्मः। आसीत् तथा व्यवस्था, परन्तु सम्प्रति तेषामेव कौशलानां विशिष्य कौशलं वयम् अभ्यासं कारयामः, आगच्छन्तु इति वयं वदामः, प्रमाणपत्रं दद्मः इति वदन् चेत् अस्तु वयं गच्छामः। तेन लाभः वर्तते। वही मैंने कहा, परोसने के तरीके में फर्क होना चाहिए। जो समाज चाहता है वही चलते हैं, वही घूमते हैं, वही गोल गोल घूमते रहते हैं। पर जो समाज चाहता है कि अभी कौशल हो, बच्चों में स्किल्ड हो, क्यों स्किल्ड नहीं थे पहले, थे पर अभी नहीं है ऐसे कहते। अभी आपको सिर्फ उन कौशलों को दिखाने का एक नया तरीका चाहिए। जो गांव के चौबूतरे पे बैठकर नाई बाल काटता था, वो आज एसी के सैलून में काटता है। तो उसके पास सर्टिफिकेट चाहिए कि मैं कट कर सकता हूं करके। तो तदर्थं कौशलस्य शिक्षणं भवेत्। प्राचीनकाले को वा कं वा प्रमाणपत्र, कस्य पार्श्वे प्रमाणपत्रम् आसीत्? कुम्भकारः किं कुम्भं न निर्माति स्म, किं तस्मिन् अस्माभिः जलं न पीयते। तर्हि एवम् अस्माभिः क्रमशः यदि वयं परिशीलनं कुर्मः तर्हि उद्देश्यानाम् अभावः कदापि अस्माकं भारतीयशिक्षायां नासीत् इति वक्तुं संशयः एव नास्ति। तर्हि उद्देश्यानि भवन्त्येव, क्रियान्वयने, अस्माकम् आचरणे, अस्माकम् अवधाने तद् अवश्यं भवेत् इति मम आशयः। एवं यदि कदाचित् समयस्य आधिक्यं तु न जातं खलु महोदय, राजकुमार महोदय? नास्ति महोदय, नास्ति। तर्हि एवं समापयितुं शक्यते महोदय। यद् विषयः अस्ति तो इच्छा अस्ति, समयः तु अधिकं नास्ति, किन्तु महोदय यद् विषयः अस्ति तो पर्याप्तं। तर्हि अधिकस्य अधिकं फलं तु न भवति खलु, अधिकस्य अधिकं फलं कदाचित् न भवेत्, तथा चिन्तनं तु अस्माकं नास्ति इति। अतः एवम् उक्त्वा अस्माभिः तादृशस्य सेतुरूपेण कार्यं करोति राष्ट्रियशिक्षानीतिः साम्प्रतिकसमाजे विद्यमान शिक्षायाम् इति वक्त्वा, एवं भारतीयज्ञानपरम्पराया सह सम्बद्धाः भूत्वा अस्माभिः आधुनिकसमाजेन सह मिलित्वा वयं यदि भारतीयज्ञानपरम्परायाम् एव भवामः इति वदामश्चेदपि कार्यं न चलति। आधुनिकसमाजे विद्यमान आवश्यकतानां पूर्तिं वयं न कुर्मश्चेत् कार्यं न भवति। तर्हि तेन सह एतस्य योजनं यथा राष्ट्रियशिक्षानीति 2020 करोति तथा अस्माभिरपि कृत्वा, तद्वदेव अस्माभिः परिशीलनं कृत्वा, तद्वद् अध्ययनं कृत्वा, तस्य वयं यदि कार्यं क्रियान्वयनं कुर्मः तर्हि अवश्यमेव अस्माकं जीवनस्य उत्थारणं भवति। एवं शिक्षायाः तदेव उक्तवान् आदौ अपि, यमुद्दिश्य अभिलक्ष्य कार्यं क्रियते तस्य तादृशलक्ष्यस्य प्राप्तिः इच्छामः तर्हि अवश्यं तदेव उद्देश्यं भवति। तर्हि तादृशस्य उद्देश्यपूर्तिः एवं करणेन एव सम्भवितुम् अर्हति इति उक्त्वा, मह्यम् अमुम् अवकाशं दत्तवद्भ्यः ज्येष्ठेभ्यः नीलाप्तिवारी महोदयेभ्यः, यद्यपि तेषां कदापि मुखपरिचयमपि नास्ति, मम नाम एव श्रुतवान् बहुवारं बहुत्र, बहूनां मुखात् तादृशाः कीर्तिपुरुषाः ते,
ज्येष्ठाः पञ्चविंशति आचार्याः महोदय, पञ्चविंशतितः समापनमस्ति न, तर्हि सर्वे आगमिष्यन्ति। आमाम् अवश्यम् अवश्यम् अवश्यम्। अस्तु। तर्हि तादृशेभ्यः ज्येष्ठेभ्यः आचार्येभ्यः प्रणतिपुरस्सरं धन्यवादान् वितनोमि। एवमेव डाक्टर् राजकुमार महोदयेभ्यः येषां अस्माकं पोस्टर् निर्माणे बहु उपकुर्वन्ति, कार्यक्रमस्य सञ्चालने बहु सहकुर्वन्ति। अनेन ज्ञायते यत् एते भारतीयज्ञानपरम्परया सह सम्बद्धाः सन् आधुनिकज्ञानपरम्परया अपि युक्तः अभिज्ञः बहु कुशलः इति वक्तुं कथने नास्ति संशयः। तादृशेभ्यः जनेभ्यः, संस्कृत अनुरागिभ्यः, एवं च संस्कृतशौर्य अनुसन्धानसंस्थानस्य ये कार्यकर्तारः, अधिकारिणः, सदस्याः, सभ्याः, एवं च ये च अत्र श्रोतारः सन्ति, तेभ्यः सर्वेभ्यः अपि मम वाचाम् इमां श्रुत्वा ये च मामपि आह्लादं जनितवन्तः, नाम आह्लादकारकाः भूताः, तेभ्यः सर्वेभ्यः अपि पुनरेकवारं हार्दान् धन्यवादान् वितीर्य अमुम् अवकाशं दत्तवेभ्यः सर्वेभ्यः अपि ज्येष्ठेभ्यः, विशिष्य राजकुमार महोदयेभ्यश्च धन्यवादान् वितीर्य अहं मम वाचाम् अत्रैव समापयामि इति। धन्यवादः। बहुत धन्यवादः महोदय। तत्र अद्य व्याख्यानस्य बहवः उत्कृष्टमस्ति। तर्हि ज्ञानस्य शिक्षा किमस्ति? यद् मुक्तिः अस्ति, यत् सर्वं शिक्षा यदि मुक्तिः अस्ति ददातु, सर्वस्य मुक्तिः नास्ति, ज्ञानस्य उपरि, समाजे उपरि आगच्छति तर्हि मुक्तिमस्ति। समाजे यदि ज्ञानमस्ति समाजं, राष्ट्रस्य विकासं भवति, समाजस्य विकासं भवति। तो शिक्षा का उद्देश्य अस्ति कि समाजस्य उत्थानं भवति, राष्ट्रस्य उत्थानं भवति। यदा शिक्षा उद्देश्य। बहुत बहुत धन्यवादः सर्वस्य। नमो नमः। धन्यवादः। प्रणामः।